इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका कामना झा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्री शेख हसीना च संयुक्तरूपेण भारत साहाय्ये प्राप्तानां त्रयाणां विकासात्मक परियोजनानाम् उद्घाटनं कृतवन्तौ। राष्ट्रपति पदासीन द्रौपदी मुर्मुः प्रावोचत् यत् लद्दाख क्षेत्रे आध्यात्मिक पर्यटनस्य व्यापकी सम्भावना दृश्यते। यूनेस्को इत्येतस्य संघटनस्य रचनात्मक नगरीय जालस्य नवीनतम सूच्यै अन्तर्गतं केरलस्य कोचिकोड नगरं साहित्यनगरम् इति रूपेण, ग्वालियर नगरं संगीतनगरम् इति रूपेण च चयनिते जाते। थाईलैंड देशेन स्वकीय पर्यटन क्षेत्रं संवर्धयितुं भारतीय नागरिकेभ्यः पारगमन पत्र मुक्त प्रवेशस्य घोषणा विहिता। अपि च प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याः मेजर ध्यानचंद राष्ट्रीय क्रीडाङ्गणे एशियाई पैरा क्रीडासु भागं भजितैः क्रीडकैः वार्तां विदधाति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्री शेख हसीना च संयुक्तरूपेण भारतं साहाय्ये प्राप्तानां त्रयाणां विकासात्मक परियोजनानाम् उद्घाटनं कृतवन्तौ। अत्रावसरे प्रधानमन्त्री प्रावोचत् यत् भारतस्य सहभागी प्रतिवेशी अस्याः प्रथमायाः नीतेः महत्वपूर्ण आयामो वर्तते। अपि च प्रशासनम् एनं सुदृढीकर्तुं वचनबद्धं वर्तते। राष्ट्रपति पदासीन द्रौपदी मुर्मुः प्रावोचत् यत् लद्दाख क्षेत्रे आध्यात्मिक पर्यटनस्य व्यापकी सम्भावना दृश्यते। राष्ट्रपतिः अद्य लेह क्षेत्रे स्वकीय सम्माने आयोजिते नागरिक समारोहे भागं भजितवती। एषा केन्द्रशासित प्रदेशस्य लद्दाखस्य द्विदिवसीय यात्रायाम् अस्ति। यूनेस्को इत्येतस्य संघटनस्य रचनात्मक नगरीय जालस्य नवीनतम सूच्यै अन्तर्गतं केरलस्य कोचिकोड नगरं साहित्यनगरम् इति रूपेण, ग्वालियर नगरं संगीतनगरम् इति रूपेण च चयनिते जाते। चयनितानि नगराणि संस्कृति रचनात्मकयोः संवर्धनं प्रति तेषां च सुदृढी प्रतिबद्धतायै मान्यतां परिचयं च मिलति। अत्रावसरे संस्कृति पर्यटन मंत्री जी किशन रेड्डी अस्याम् उपलब्धौ सर्वेभ्यः हितधारकेभ्यः वर्धापनानि प्रदत्तवन्तः। विश्व नगर दिवसावसरे यूनेस्को इत्येतस्य महानिदेशकेन ऑड्रे अजोले इत्यनेन तस्य पदनाम अनन्तरं विश्वस्य 55 नगराणि यूनेस्को इत्यस्य रचनात्मक नगर जाले सम्मिलितानि जातानि। थाईलैंड देशेन स्वकीय पर्यटन क्षेत्रं संवर्धयितुं भारतीय नागरिकेभ्यः पारगमन मुक्त प्रवेशस्य घोषणा विहिता। थाईलैंड देशीयेन प्रधानमन्त्रिणा श्रेया थाविसीन इत्यनेन ह्यः मन्त्रिमण्डलस्य उपवेशनस्य अनन्तरं वार्ताहरेण संसूचितं यत् अस्य वर्षस्य नवम्बर मासस्य 10 दिनाङ्कतः अग्रिम वर्षस्य मई मासस्य 10 दिनाङ्कं यावत् भारतीय पर्यटकाः पारगमन पत्रेण विनेव थाईलैंड देशे प्रविष्टुं शक्नुवन्ति। ताइवान देशेन अपि बृहत्तमायां संख्यायां पर्यटकान् आकृष्टुम् एषा सदृशी योजना समारब्धा। ध्येयं वर्तते यत् थाईलैंड देशः सितंबर मासे चीन देशीय पर्यटकेभ्यः पारगमन पत्रस्य आवश्यकता समाप्तिः कृता अस्ति। थाईलैंड देशाय पर्यटनस्य स्रोतरूपेण भारतं चतुर्थ स्थानं भजते। भारतम् अतिरिच्य सर्वाधिक संख्या मलेशिया, चीन, दक्षिण कोरिया देशानाम् अस्ति, ये थाईलैंड देशे पर्यटक रूपेण समागताः। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति।
प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याः मेजर ध्यानचन्द राष्ट्रिय क्रीडाङ्गणे एशियाई पैरा क्रीडासु भागं भजितैः क्रीडकैः वार्तां विदधाति। अयं कार्यक्रमः क्रीडकानां सर्वोत्कृष्ट उपलब्धये वर्धापनाय आयोज्यते। प्रधानमन्त्री क्रीडकानां भविष्यस्य क्रीडास्पर्धायै प्रोत्साहनं प्रददाति। एतस्मिन् कार्यक्रमे क्रीडकाः तस्य मार्गनिर्देशकाः भारतीय पैरालम्पिक समितिः अधिकारिणाः भागं भजन्ति। राष्ट्रपति उपराष्ट्रपतिः प्रधानमन्त्री च आंध्र प्रदेश छत्तीसगढ़ हरियाणा कर्नाटक केरल मध्य प्रदेश पंजाब लक्षद्वीप पुद्दुचेरी राज्याणां स्थापना दिवसावसरे जनेभ्यः शुभकामनाः प्रदत्तवन्तः। एकस्मिन् सामाजिक अंतर्जाल संदेशे राष्ट्रपतिः सर्वेषां राज्याणां केन्द्रशासित प्रदेशानां प्रगतिं याचितवती। अन्य जनानां प्रसन्नतायै समृद्ध्यै च प्रार्थना कृता। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी एतेषां प्रदेशां स्थापना दिवसे जनेभ्यः शुभकामनाः प्रदत्तवान्। हरियाणा दिवसम् आलक्ष्य प्रधानमन्त्री कथितवान् यत् एतेन राज्येन देशे कृषि रक्षा सादृशेषु क्षेत्रेषु सर्वदा स्वकीयेन योगदानं प्रदत्तम्। मध्यप्रदेशस्य प्रधानमन्त्री प्रवोचत् यत् राज्यम् इदं प्रतिदिनम् उच्चतां प्राप्नोति। अमृतकाले अपि देशस्य संकल्पं पूरितुं योगदानं प्रदीयते। छत्तीसगढ़ जनेभ्यः शुभकामना प्रददन् श्री मोदी अवदत् यत् अस्य राज्यस्य जनानां सजीवता विशेष राज्यं विनिर्माति राज्यस्य संस्कृति वर्धनेन आदिवासी जनानां महत्वपूर्णं योगदानं वर्तते। कर्नाटक दिवसे प्रधानमन्त्री कन्नड राज्योत्सव अवसरे वर्धापनानि प्रददन् कथितवान् यत् एतस्य राज्यस्य जनाः सद्याः बुद्धिमन्तः च सन्ति। राज्यस्य महान यात्रायै स्वकीये योगदानं प्रदन्ति। आंध्र प्रदेशस्य जनेभ्यः शुभकामनाः कथयन् श्री मोदी प्रावोचत् यत् अस्य राज्यस्य जनाः अविश्वसनीय प्रतिभाया संकल्पेन च सह विभिन्नेभ्यः क्षेत्रेभ्यः कार्यं कृतवन्तः। केरल पिरावि दिवसावसरे च प्रधानमन्त्रिणा राज्यस्य जनेभ्यः शुभकामनाः प्रदत्ताः। प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे नवदिल्ल्याः प्रगति मैदाने इत्यस्मिन् विश्व खाद्य भारत त्रयोविंशत्याधिक-2000 प्रदर्शन्याः उद्घाटनं करिष्यति। त्रिदिवसीयस्य अस्य कार्यक्रमस्य आयोजनं खाद्य प्रसंस्करण उद्योग मन्त्रालयेन क्रियते। अस्य कार्यक्रमस्य लक्ष्यं भारतस्य समृद्ध योज्ये संस्कृते परिचयं वर्तते। आकाशवाण्याः समं साक्षात्कारे खाद्य प्रसंस्करण उद्योग मन्त्रालयस्य सचिवा अनीता प्रवीणः प्रोक्तवती यत् एतस्मिन् कार्यक्रमे 23 राज्याणाम् अन्येषां देशानां भूयो अपि 1200 प्रदर्शकाः भागं भजिष्यन्ति। सचिवायाः साक्षात्कारः आकाशवाण्याः FM गोल्ड प्रवाहिकातः रात्रौ 9:15 प्रसारिष्यते। केन्द्रीय श्रम वृत्ति मंत्री भूपेन्द्र यादवः प्रोक्तवान् यत् कर्मचारी भविष्य निधि संगठनम् EPFO इति देशस्य जनान् सामाजिक सुरक्षां प्रदातुं विश्वस्य बृहत्तमं संगठनं वर्तते। नवदिल्ल्याम् अन्तर्जालमाध्यमेन संगठनस्य एकसप्ततितमे स्थापना दिवसस्य अवसरे श्री यादवः प्रोक्तवान् यत् EPFO इत्यस्य उद्देश्यम् अत्यधिक प्रौद्योगिक्याः माध्यमेन सार्वभौमिकतां विस्तारितुं स्वहितधारकाणां सेवाप्रदानं सुनिश्चितकरणम् अस्ति। आदौ मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्री शेख हसीना च संयुक्तरूपेण भारतसाहाय्ये प्राप्तानां त्रयाणां विकासात्मक परियोजनानाम् उद्घाटनं कृतवन्तौ। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रावोचत् यत् लद्दाख क्षेत्रे आध्यात्मिक पर्यटनस्य व्यापकी संभावना दृश्यते। इति वार्ताः।